ॐ नमश्चण्डिकावै ऋषिरुवाच देवासुरमभुद्युध्यं पूर्णोऽमवत्शतं पुरा महिषेशूराणामोधिवे देवानाञ्चो पुरन्दरे तत्राशूरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुराः तताः पराजिता देवाः पद्मोजोनिं प्रजापतिं पुरोष्कित्रो गतास्तत्रो यत्रेशो गरुरोध्वजौ यथावृत्त्यं तयुस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथया माशूरदेवाभिभवविस्तरं सूर्येन्द्राग्नो नीलेन्दूनां व्योमश्च वरुणश्च च अन्येषाञ्चाधिकारांश स एव मेवाधितिष्ठति सर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वो ममरारि विचेष्टितं शरणञ्च प्रपन्याः स्मो वधस्तस्यो विचिन्तताम् इत्यां निशम्नो देवानां वचांसि मधुसूदनाः चकारो कोपं शम्भुश्च भ्रूकुटिकुटिलाननौ ततोऽति कोपोपूर्णस्यो चक्रिणो वदनात्तताः निश्चक्रां महत्तेजो ब्रह्मणः शङ्करस्योच अन्येषाञ्चैव देवानां शक्रादीनां शरीरताः निर्गतं सुमहत्तेजस्तो चैक्यं समगच्छत अतीव तेजसाः कूटं ज्वलन्तमिव पर्वतं दध्रीषुस्ते शुरास्तत्रो ज्वालाव्याप्तो दिगम्बरम् अतुलं तत्रो तत्तेजाः सर्वो देवो शरीरजम् एकस्यां तद्भुन्यारी व्याप्तो लोकोत्रयं दिशा यद्भुज्यां भवं तेजो स्तेन जायतो तन्मुखं जाम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यां चैन्द्रेण चाभवत् वारुणेन च जङ्घुरो नीतम्बोस्तेजसा भुवाः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनाञ्च कराङ्गुल्याः कौबेरेञ्च नासिका तस्यास्तु दन्त्याः सम्भुताः प्रजापत्येन तेजसा नयोनो त्रितयं यज्ञे तथा पावको तेजसा भ्रुवौ च सन्धयस्तेजाः श्रवणावनीलस्यौ च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा तताः समस्तदेवानां तेजोराशिसमुद्भवान् तं विलोक्यमुदं प्रापुरमारा महिषार्दिताः शूलं शूलाद्विनिष्कृष्यो ददौ तस्यै पिनाकोद्धृक् चक्रं च दत्तवान् कृष्णाः समुत्पाद्यो स्वाचक्रताः शङ्खान् च वरुणाः शक्तिं ददौ तस्यै हुताशनाः मारुतो दत्तो वांश्चापं वानपूर्णे तथेषुधि वज्रोमिन्द्राः समुत्पाद्यो कुशिलाद्मराधिपाः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद् व्योमदण्डं पाशोञ्चाम्बूपतिर्ददौ प्रजापतिश्चाक्षुमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु नीजरश्मिन् दिवाकराः कालश्चोदत्यावन् खड्गं तस्याश्चर्मो च निर्मलं हिरोदश्चामलं हार्मजोरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च
अर्धो चंद्रम तथा शुभ्रम केयूरां सर्वबाहुषु नुपुरो विमलौ तद्वत् ध्रुवैवेयको मनुत्यमम् अंगुरीयो करत्नानि समस्त्याशंगुलीषु च विश्वकर्मा ददौ तस्मै परुषुञ्चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भिद्यञ्च दंशनम् अम्लान पंकजां मालां शीरशूरशी चापरम् अद्दजो जलधीस्तस्यै पंकजञ्चाति शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्नं शूरया पानपत्रं धनादिपाः शेषश्चो सर्वनागेशो महामोनि विभूषितं नागुहारं ददौ तस्मै धत्तेयः पृथिवीमेमाम् अन्यैरोऽपि शूरैर्देवी भूषणैरायुधैस्तथा सन्मानिता ननादच्वै षट्हासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णो मा पुरीतं नभाः अमायताति महता प्रतिशब्दो महानभूत् चक्षुभो सकलालोकाः समुद्राश्चो चकम्पिरे चचाल वसुधा चेलु सकलाश्चो महीधराः जयेति देवाश्च मूदा तामूचु सिंहवाहिनीं तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तया दृश्या समस्तं संशुद्धं त्रैलोक्यो ममरारयाः सन्नधाखिलसैन्यास्ते सोमुक्तो स्तूरदायुधाः आह किमेतदीति क्रोधादाभास्य महिषासुराः अबोधावत्तत्शब्दो मशेषैरो सुरैवृतो सददर्शो ततो देवीं व्याप्तो लोकोत्रयं तिषा पादाक्रान्ता नतो भूमं किरीटल्ली हिताम्बरं शोभिता शेषपातालं धनुर्जानि वनेनो तां दिशभुजसहस्रेण समन्त्याद्व्याप्यो संस्थितं तताह प्रबभ्रीतयुध्यां तया दिव्यासुरद्दिशां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितो दिगन्तरीं महिषासुरसेनानि चिक्षुराख्यो महासुराः युधे चामराश्चान्वै चतुरङ्गबलान्विताः रथानां यूतैशरभिः रुदग्राक्षो महासुराः अयुद्धोतायुधानाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च निजूतैरशीलो मा महासुराः अयुतानां शतै शरोभिर्बाष्कलो युयुधे रणे गजोबाजिसहस्रै घैरनेकै परिवारिताः वीतरथानां कोट्या च युद्धे तस्मिन् युद्धत विरालाख्योतानाञ्च पञ्चाशद्भिरथायुतै युयुधे संयुगे तत्र रथानां परिवारिताः अन्ये च तथायुताश रथानागो हैर्वृताः युयुधु संयुगे दिव्याः सहो तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानाञ्च वृतो युद्धे तत्राभून्महिषासुराः कुमोरैर्भिन्दिपालश्च शक्तिभिर्मुसलैस्तथा युयुधु संयुगे दिव्या खर्गै परुषुपट्टिशै केचिच्च चिक्षिपुशक्ति केचित् पाशंस्तथा परे देवीं खर्गो प्रहारैस्तु ते त्वां हन्तुं प्रचक्रमु शापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेदो निजशस्त्रास्त्रो वर्षिणी अनायस्तानुना देवी स्तूयमाना शुरुर्षिभिः मुमुचाशूरदेहेषु शस्त्राण्यस्त्राणि चण्डिका सोऽपि क्रुद्धो धृतषटो दिव्या बाहुनो केशरी
चचाराशूरसैन्येषु वनिष्यीबहुताशनाः निःशासन्मुमुचेयांश्च युध्यमानारण्यम्बिका तेऽवुषध्वसम्भुता गणाः शतो सहस्रोषो जुजुधुस्ते परुषुभिर्भिन्दीपालाशिपट्टिशै नाशयन्तो शूरगणान् देवी शक्तूपबृंहिताः अबादयन्तो पठान्गणाः शङ्खांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धो महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शातोषो निजघानमहासुरान् पातयामास चैवन्यान् घण्ट्याश्वान् विमोहितान् असुरान् भुवि पाशेन बध्या चन्यान् कर्षयत् केचिद्विधाकृतास्तीक्ष्णै खड्गोपातैस्तथा परे विपतितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुशलेन वृषं हताः केचिन्निपातिता भूमौ भिन्याः शूलेन वक्षसि निरन्तराः शरौघेन कृताः केचिद्रणाजिरे सेनानुकारिणाः प्राणान् मुमुचुस्त्रिदशरदनाः केषाञ्चिद्बाहुवश्छिन्ना छिन्नो ग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्तो परे पेतुरुर्व्यां महासुराः एकबाहुवो शीचरणाः केचिद्दिव्याः द्विधाकृताः छिन्नेऽपि चन्ने शिरसि पतिताः पुनरुत्थिताः कबन्ध्या जुजुधुर्दिव्या गृहीतो परमायुधाः नन्ऋतुश्चापरे तत्र युद्धे तूर्यो लयास्थिताः कबन्धाश्छिन्नो शिरसाः खड्गो शक्तिष्ठिपानया तिष्ठो तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वै रशुरैश्च वसुन्धरा अगम्याशा भवत्तत्र जत्राभूत्स महारणाः शनीतौघा महानद्याः शब्दास्तत्र विशुश्रुवो मध्ये चाशुरो सैन्यस्य वारणाशूरबाजिनां शनेन तन्महासैनो मशुराणां तथाम्बिका निन्नेषायं यथा वह्नि स्त्रीनो दारु महाचयं स च सिंहो महानादो मत्सृजन्धीतकेशराः शरीरेभ्यो मरारीणा मशूनीव विचिम्बति दिव्यागणैश्चोतैस्तत्र कृतं युद्धं तथासुरै यथैषां तुतुषुर्देवाः पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधाः